ॐ स्वस्ति इन्द्रो वृषभाः स्वस्ति नः कूका विश्वदेवाः स्वस्ति नस्पार्जो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु प्रगदश्वामरुतः वृष्णिमातरः शुभं जावानो विदधे कुजगमयः अग्निदिव्या नमः सूर्यचक्षसो विश्वेनो शरदो अन्तिदेवा यत्रानश्चक्राजर्षं तनूनां मा पुत्रासो जत्र पितरो हवन्ति मानो देवौ शान्ति अन्तरिषुभं शान्तिः पृथिवी शान्तिरापा शान्तिरोखदयः शान्तिः वनस्पतयः शान्ति विश्वे देवाः शान्ति ब्रह्म शान्ति शरवद्वं शान्ति शान्तिरेव शान्ति श्यामा शान्तिरेधि यतो यतार्हमीहसे ततो नो अभयं कुरु हटा